श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः। ओम वंदामहे महोद्दंडदोर्दंडौ रघुनंदनौ तेजो निर्जितमार्तंडमंडलौ लोकनंदनौ हनुमत्समवेताय हरीशाभीष्टदायिने वालिप्रमथनाय अस्तु महाधीराय मङ्गलम्। सञ्जीवनं मैथिलकन्यकायाः सौन्दर्यसर्वस्वमहानिधानं शशाङ्कपङ्केरुहयोः समानं रामस्य वन्दे रमणीयमास्यम्। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डः प्रथमः सर्गः। रामविप्रलम्भावेशः। सतां पुष्करणीं गत्वा पद्मोत्पलझषाकुलां रामः सौमित्रिसहितो विललापाकुलेन्द्रियः। सतां पुष्करणीं गत्वा पद्मोत्पलझषाकुलां रामः सौमित्रिसहितो विललापाकुलेन्द्रियः। तत्सदिष्ट्वैव तां हर्षादिन्द्रियाणि च कम्पिरे स कामवशसम्पन्नः सौमित्रिमिदमब्रवीत्। सौमित्रे शोभते पम्पां वैदूर्यविमलोदकां पुल्लपद्मोत्पलवती शोभिता विविधैर्द्रुमैः। सौमित्रे पश्य पम्पायाः काननं शुभदर्शनं यत्र राजन्ति शैलाभां द्रुमाः स्वशिखरा इव। मान्तु शोकाभिसन्तप्तं माधयः पीडयन्ति वै भरतस्य च दुःखेन वैदेह्याहरणेन च। शोकार्तस्यापि मे पम्पां शोभते चित्रकाननां व्यवकीर्णा बहुविधैः पुष्पैः शीतोदका शिवा। नलिनैरपि सञ्छन्नां ह्यत्यर्थं शुभदर्शनां सर्पव्यालानुचरिता मृगद्विजसमाकुला। अधिकं प्रतिभात्येतन्नीलपीतं तुदुषाद्वलं द्रुमाणां विविधैः पुष्पैः परिस्तोमैरिवार्पितम्। पुष्पभारसमृद्धानि शिखराणि समन्ततः लताभिः पुष्पिताग्राभिः उपगूढानि गर्वतः। सुखानिलोऽयं सौमित्रे कालः प्रचुरमन्मथः गन्धवान् सुरभिर्मासो जातपुष्पफलद्रुमः। पश्यरूपाणि सौमित्रे वनानां पुष्पशालिनां सृजतां पुष्पवर्षाणि तोयं तोयमुचामिव। प्रस्तरेषु च रम्येषु विविधोः काननद्रुमाः वायुवेगप्रचलिताः पुष्पैरवकिरन्ति गाम्। पतितैः पतमानैश्च पादपस्थैश्च मारुतः कुसुमैः पश्य सौमित्रे क्रीडन्निव समन्ततः। विक्षिपन् विविधाः शाखाः नगानां कुसुमोत्कचाः मारुतश्चलितस्थानैः षट्पदैरनुगीयते। मत्तकोकिलसन्नादैः नर्तयन्निव पादपान् शैलकन्दरनिष्क्रान्तः प्रगीत इव चानिलः। तेन विक्षुपतात्यर्थं पवनेन समन्ततः अमी संसक्तशाकाग्रां ग्रथिता इव पादपाः। स एष सुखसंस्पर्शो वातिचन्दनशीतलः गन्धमभ्यावहन् पुण्यं
श्रमापनयनोऽनिलः अमी पवनविक्षिप्तां विनदन्तीव पादपाः षट्पदैरनुकूजद्भिर्वनेषु मधुगन्धिषु गिरिप्रस्थेषु रम्येषु पुष्पवद्भिर्मनोरमैः संसक्तशिखराशैलां विराजन्ते महाद्रुमैः पुष्पसञ्छन्नशिखरां मारुतोक्षेपचञ्चलाः अमी मधुकरोत्तंसाः प्रगीता इव पादपाः सुपुष्पितां स्तुपश्येमान् कर्णिकारान् समन्ततः हाटकप्रतिसञ्छन्नान् नरान् पीताम्बरानिवाम् अयं वसन्तः सौमित्रे नानाविहगनादितः सीतया विप्रहीणस्य शोकसन्दीपनो ममाम् मां हि शोकसमाक्रान्तं सन्तापयति मन्मथः रुष्टः प्रवदमानश्च मामाह्वयति कोकिलः एष दात्यूहको हृष्टो रम्ये मां वननिर्झरे प्रणदन् मन्मथाविष्टं शोचयिष्यति वक्ष्मणाम् श्रुत्वैतस्य पुरा शब्दमाश्रमस्ता मम प्रियां मामाहूय प्रमुदिता परमं प्रत्यनन्दताम् एवं विचित्राः पतगा नानारावविराविणः वृक्षगुल्मलताः पश्यां सम्पतन्ति समन्ततः विमिष्ट्रा विहगा पुंभिरात्मव्यूहाभिनन्दिताः भृङ्गराजप्रमुदिताः सौमित्रे मधुरस्वराः अस्याः कोले प्रमुदिताः शकुनाः सङ्गशस्त्रिः दात्यूहरतिविक्रन्दैः पुंस्कोकिलरुतैरपि स्वनन्ति पादपाश्चेमे ममानङ्गप्रदीपनाहम् अशोकस्तबकाङ्गारः षट्पदस्वननिस्वनः मां हि पल्लवताम्रार्चेर्वसन्ताग्निः प्रदक्ष्यति न हि तां सूक्ष्मपक्ष्माक्षीं सुकेशीं मृदुभाषिणीम् अपश्यतो मे सौमित्रे जीवितेऽस्ति प्रयोजनम् अयं हि दैतस्तस्याः कालो रुचिरकाननः कोकिलाकुलसीमान्तो दयिताया ममानघां मन्मथाया सम्भूतो वसन्तगुणवर्धितः अयं मां धक्षते क्षिप्रं शोकाग्निर्न चिरादिवाम् अपश्यतस्तां दयितां पश्यतो रुचिरद्रुमान् ममायमात्मप्रभवो भूयस्त्वमुपयास्यति अदृश्यमाना वैदेही शोकं वर्धयतीह मे दृश्यमानो वसन्तश्च स्वेदसंसर्गदूषकः मां हि सा मृगशा भाक्षि चिन्ताशोकबलाकृताम् सन्तापयति सौमित्रे क्रूरश्चैत्रो वनानिलः अमी मयूराः शोभन्ते प्रनृत्यन्तस्ततस्ततः स्वैः पक्षैः पवनोद्धूतैर्गवाक्षैः स्फाटिकैर्वां शिखिनीभिः परिवृतास्ता एते मदमूर्छिताः मन्मथाभिप्रीतस्य मम मन्मथवर्धनोऽहं पश्य लक्ष्मणनृत्यन्तं मयूरमुपनृत्यति शिखिनी मन्मथा तैषां भर्तारं गिरिसानुषो तामेव मनसा रामां मयूरोऽप्युपधावति वितत्य रुचिरो पक्षो
ऋतैरुपः सन्निवां मयूरस्य वने नूनं रक्षसा न हृता प्रिया तस्मान्नृत्यति रम्येषु वनेषु सह कान्तया मम त्वयं विना वासः पुष्पमासे सुदुःसहः पश्य लक्ष्मणसंरागं तिर्यज्ञो निगतेष्वपि यदेषा शिखिनी कामात् भर्तारमभिवर्तते ममाप्येवं विशालाक्षी जानकी जातसम्भ्रमा मदनेनाभिवर्तेतां यदि नापहृता भवेत् पश्य लक्ष्मणपुष्पाणि निष्फलानि भवन्ति मे पुष्पभारसमुद्धानां वनानां शिशिरात्यये रुचिराण्यपि पुष्पाणि पादपानामतिश्रिया निष्फलानि महीं यान्ति समं मधुकरोत्करैः नदन्ति कामं मुदिताहं शकुनाः सङ्गशः कलम् आक्रयन्त इव अन्योन्यं कामोन्मादकरा ममाम् वसन्तो यदि तत्रापि यत्र मे वसति प्रिया नूनं परवशा सीता सापि शोचत्यहं मताम् नूनं न तु वसन्तोऽयं देशं स्पृशति यत्र सा कथं ह्यसितपद्माक्षी वर्तयेत् सा मया विना अथवा वर्तते तत्र वसन्तो यत्र मे प्रियां किं करिष्यति शुश्रोणी सा तु निवर्तिता परैः श्यामा पद्मपलाशाक्षी मृदुपूर्वाभिभाषिणी नूनं वसन्तमासाद्य परित्यक्ष्यति विवितम् दृढं हि हृदये बुद्धिर्मम सम्प्रति वर्तते नालं वर्तयितुं सीता साध्वी मद्विरहं गता मयि भावो हि वैदेह्यात् त्वत्ततो विनिवेशितः ममापि भावः सीतायां सर्वथा विनिवेशितः एष पुष्पवहो वायुः सुखस्पर्शो हिमावहः तां विचिन्तयतः कान्तां पावकप्रतिमो ममां सदा सुखमहं मन्ये यं पुरा सह सीतया मारुतः स विना सीतां शोकं वर्धयते ममाम् तां विना सविहङ्गोऽसौ पक्षी प्रणदितस्तदा वायसः पादपगतः प्रहृष्टमभिनर्दति एष वै तत्र वैदेह्यां विहगः प्रतिहारकः पक्षीमां तु विशालाक्षोऽहं समीप उपनेष्यति शृणु लक्ष्मणसन्नादं वने मदविवर्धनं पुष्पिताग्रेषु वृक्षेषु द्विजानाम् उपकूजताम् विक्षिप्तां पवनेनैतामसौ तिलकमञ्जरीं षट्पदः सहसाभ्येति मदोद्धूतामिव प्रियाम् कामिनामयमत्यन्तम् अशोकः शोकवर्धनः स्तबकैः पवनोत्क्षिप्तैस्तर्जयन्निव मां स्थितः अमी लक्ष्मण दृश्यन्ते छूताः कुसुमशालिनः विभ्रमोत्सिक्तमनसः साङ्गरागानरायुवाम् सौमित्रे पश्य पम्पायाः चित्रासु वनराजिषु किन्नरा नरशार्दूला विचरन्ति ततस्ततः इमानि शुभगन्धीनि पश्य लक्ष्मण सर्वशः नलिनानि प्रकाशन्ते जले तरुणसूर्यवत्
एषा प्रसन्नसलिलां पद्मनीलोत्पलायुतां हंसकारण्डवाकीर्णा पम्पा सौगन्धिकान्वितां जले तरुणसूर्याभैः षट्पदाहतकेसरैः पङ्कजैः शोभते पम्पा समन्ताद्दविसंवृताम् चक्रवाकयुता नित्यं चित्रप्रस्थवनान्तरां मातङ्गमृदयूथैश्च शोभते सलिलार्तिभिः पवनाहितवेगाभिर्ऊर्मिभिर्विमलेऽम्भसि पङ्कजानि विराजन्ते ताड्यमानानि लक्ष्मणाम् पद्मपत्रविशालाक्षीं सततं प्रियपङ्कजाम् अपश्यतो मे वैदेहीं जीवितं नाभिरोचते अहो कामस्य वामत्वं योगतामपि दुर्लभां स्मारयिष्यति कल्याणीं कल्याणतरवादिनीं शक्यो धारयितुं रामो भवेदभ्यागतो मयां यदि भूयो वसन्तो मां न हन्यात् पुष्पितद्रुमः यानि स्म रमणीयानि तया सह भवन्ति मे तान्येव रमणीयानि जायन्ते मे तया विना पद्मकोशपलाशानि द्रष्टुं दृष्टिर्हि मन्यते सीतायाः नेत्रकोशाभ्यां सदृशानीति लक्ष्मणाम् पद्मकेसरसंसृष्टो वृक्षान्तरविनिसृतः निःश्वास एव सीताया वातिवायुर्मनोहरः सौमित्रे पश्यपम्पाया दक्षिणे गिरिसानुनी पुष्पितां कर्णिकारस्य यष्टिं परमशोभनाम् अधिकं शैलराजोऽयं धातुभिः सुविभूषितः विचित्रं सृजते रेणुं वायुवेगविघट्टितम् गिरिप्रस्थास्तु सौमित्रे सर्वतः सम्प्रपुष्पितैः निष्पत्रैः सर्वतो रम्यैः प्रदीप्ता इव किंशुकैः पम्पातीररुहाश्चेमे संसक्ता मधुगन्धिनः मालती मल्लिका षण्डाः करबीराश्च पुष्पिताः केतक्यः सिन्धुवाराश्च वासन्त्यश्च सुपुष्पिताः माधव्यो गन्धपूर्णाश्च कुन्दगुल्माश्च सर्वशः बिरिचिल्वा मधुकाश्च वञ्जुला वकुलास्तथा चम्पकास्तिलकाश्चैव नागवृक्षाः सुपुष्पिताः नीपाश्च वर्णाश्चैव खर्जूराश्च सुपुष्पिताः पद्मकाश्चोपशोभन्ते नीलाशोकाश्च पुष्पिताः लोद्राश्च गिरिपृष्ठेषु सिंहकेसरपिञ्जराः अङ्कोलाश्च कुरण्टाश्च पूर्णकाः पारिभद्रकाः छूताः पाटलेश्चैव कोविदाराश्च पुष्पिताः मुचलिन्दार्जुनाश्चैव दृश्यन्ते गिरिसानुषु केतकोद्दालकाश्चैव शिरीषाः शिंशुपादवाः शाल्मल्यः किंशुकाश्चैव रक्ताः कुर्बकास्तथा तिनिशा नक्तमालाश्च चन्दनाः स्पन्दनास्तथा हिन्तालास्तिलकाश्चैव नागवृक्षाश्च पुष्पिताः पुष्पितान् पुष्पिताग्राभिर्लताभिः परिवेष्टितां द्रुमान् पश्येह सौमित्रे पम्पाया रुचिरान् बहून् वातविक्षिप्तविटपान् यथा सन्नान् द्रुमानिमान्
लताः समनुवेष्टन्ते मत्ता युववरस्त्रियः पादपात् पादपं गच्छन् शैलां शैलं वनाद्वनं वातिनैकरसास्वादः सम्मोदितवैवानिलः केचित् पर्याप्तकुसुमाः पादपा मधुगन्धिनः केचिन्मुकुलसंवीताः श्यामवर्णा इवा बभुः इदं मृष्टमिदं स्वादु प्रफुल्लमिदमित्यपि रागमत्तो मधुकरः कुसुमेष्वलीयते निलीय पुनरुत्पत्त्यां सहसान्यत्र गच्छति मधुलुब्धो मधुकरः पम्पातीरद्रुमेष्वसौ यं कुसुमसङ्घातैरुपस्तीर्णारुसुखा कृता स्वयं निपतितैर्भूमिः शयनप्रस्तरैरिव विविधा विविधैः पुष्पैस्तैरेव नगसानुषु विशीर्णैः पीतरक्ताः सौमित्रे प्रस्तराः कृताः हिमान्ते पश्य सौमित्रे वृक्षाणां पुष्पसम्भवं पुष्पमासे हि तरवः सङ्घर्षादिव पुष्पितोः आह्वयन्त इवान्योन्यं नगाः षट्पदनादितोः कुसुमोत्तं सबिटपाः शोभन्ते बहुलक्ष्मणाम् एष कारण्डवः पक्षी विगाख्या सलिलं शुभं रमते कान्तया सार्धं काममुद्दीपयन् मम मन्दाकिन्यास्तु यदिदं रूपमेवं मनोहरं स्थाने जगति विख्याता गुणास्तस्या मनोरमाः यदि दृश्येत सा साध्वी यदि चेकावसेमहि स्पृहयेयं न शक्राय नायोध्यायैरघूत्तमा न केवं रमणीयेषु शाद्वलेषु तया सह रमतो मे भवेत् चिन्ता न स्पृहान्येषु वा भवेत् अमीः विविधैः पुष्पैस्तरवो रुचिरच्छदाः काननेऽस्मिन् विना कान्तां चित्तमुन्मादयन्ति मे पश्यसीतजलां चेमां सौमित्रे पुष्करायुतां चक्रवाकानुचरितां कारण्डवनिषेविताम् प्लवैः क्रौञ्चैश्च सम्पूर्णां वराहमृगसेविताम् अधिकं शोभते पम्पां विकूचद्भिर्विहङ्गमैः दीपयन्तीव मे काभं विविधा मुदिता द्विजाः श्यामां चन्द्रमुखीं स्मृत्वा प्रियां पद्मिनिवेक्षणाम् पश्वसानुषु चित्रेषु मृगीभिः सहितान् मृगान् मां पुनर्मृगशावाक्ष्यां वैदेह्या विरहीकृतं व्यथयन्तीव मे चित्तं सञ्चरन्तस्ततस्ततः अस्मिन् सानुनिरम्यैः मत्तद्विजगणायुते पश्येयं यदि तां कान्तां ततः स्वस्ति भवेन्मम जीवेयं खलु सौमित्रे मया सह सुमध्यमाम् सेवते यदि वैदेही पम्पायाः पवनं सुखं पद्मसौगन्धिकवहं शिवं शोकविनाशनं धन्या लक्ष्मणसेवन्ते पम्पोपवनमारुतं श्यामा पद्मपलाशाक्षी प्रिया विरहिता मयाम् कथं धारयति प्राणान् विवशा जनकात्मजां किन्नु वक्ष्यामि राजानं धर्मज्ञं सत्यवादिनं सीताया जनकं पृष्टः
कुशलं जनसंसदि या मामनुगता मन्दं पित्रा प्रस्थापितं वनं सीता सत्प्रथमास्ताय क्वनु सा वर्तते प्रिया तया विहीनः कृपणः कथं लक्ष्मणधारये या मामनुगता राज्यात् भ्रष्टं विगतचेतसं तच्चार्वञ्चितपक्ष्माक्षं सुगन्धी शुभमव्रणम् अपश्यतो मुखं तस्याः सीदते वा मनो ममां स्मितहास्यान्तरयुतं गुणवन्मधुरं हितम् वैदेक्या वाक्यमतुलं कदा श्रोष्यामि लक्ष्मणां प्राप्य दुःखं वनेषा मां सा मां मन्मथकर्षितम् नष्टदुःखे वा सृष्टे वा साध्वी साध्वभ्यभाषता किं नु वक्ष्यामि कौसल्याम् अयोध्यायां दुपात्मजां क्व सा स्नुषेति पृच्छन्तीं कथं जातिमनस्विनीं गच्छ लक्ष्मण पश्य त्वं भरतं भ्रातृवत्सलम् न ह्यहं जीवितुं शक्तस्तामृते जनकात्मजाम् इति रामं महात्मानं विलपन्थमनाथवत् उवाच लक्ष्मणो भ्राता वचनं युक्तमव्ययम् संस्थम्ब राम बद्धन्ते मा शुचः पुरुषोत्तमाम् नेदृशानां मतिर्मन्दा भवत्य कलुषात्मनां स्मृत्वा वियोगजं दुःखं चदस्नेहं प्रिये जने अतिस्नेहपरिष्वङ्गाद् वर्तिरार्द्रापि वक्ष्यते यदि गच्छति पातालं ततो कियदिकमेव वां सर्वथा रावणस्तावन्न भविष्यति राघवां प्रवृत्तिर्लभ्यतां तावत् तस्य पापस्य रक्षसः ततो खास्यति वा सीतां निधनं वा गमिष्यति यदि याति दितेर्गर्भं रावणः स सीतयां तत्राप्येनं हनिष्यामि न चेद्दास्यति मैथिलीं स्वास्थ्यं भद्रं भजस्वार्यां त्यजतां कृपणामतिः अर्थो हि नष्टकार्यार्थैर्नायत्नैर्नाधिगम्यते उत्साहो बलवानार्या नास्त्युत्साहात् परं बलम् सोत्साहस्यापि लोकेषु न किञ्चिदपि दुर्लभम् उत्साहवन्तमः पुरुषा नावसीदति कर्मसु उत्साहमाममाश्रित्य प्रतिलप्स्याम जानकीं चदतां कामवृत्तत्वं शोकं सन्नस्य पृष्ठतः महात्मानं कृतात्मानम् आत्मानं नावबुध्यसे एवं सम्बोधितस्तत्र शोकोपहतचेतनः यस्य शोकं च मोहं च ततो धैर्यमुपागमत् सोऽभ्यतिक्रामदव्यग्रस्तामचिन्त्य पराक्रमः रामः पम्पां सुरुचिरां रम्यां पारिप्रवद्रुमां निरीक्षमाणः सहसा महात्मा सर्वं वनं निर्जरकन्दरांश्च उद्विग्नचेताः सह लक्ष्मणेन विचार्य दुःखोपहतः प्रतस्ते तं मत्तमातङ्गविलासगामी गच्छन्तमव्यग्रमना महात्मा स लक्ष्मणो रागमिष्टचेष्टो ररक्षरम्भेण बलेन चैवां तावृष्यमूकस्य समीपचारी चरन्ददष्ट्राद्भुतदर्शनीयो शाखामृगाणामधिपस्तरस्वी वितत्रसे नैव चिच्छेष्ट किञ्चित्
सतो महात्मा गजमन्दगामी शाकामृगस्तत्र चिरं चरन्तौ दृष्ट्वा विषादं परमं जगामां चिन्तापरीतो भयभारभग्नः तमाश्रमं पुण्यसुखं शरण्यं सदैव शाखामृगसेवितान्तं तत्राश्च दृष्ट्वा हरयोऽभिजग्मु महोजसौ राघवलक्ष्मणौ तौ तमाश्रमं पुण्यसुखं शरण्यं सदैव शाखामृगसेवितान्तं तत्राश्च दृष्ट्वा हरयोऽभिजग्मु महोजसौ राघवलक्ष्मणौ तौ इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे प्रथमः सर्गः। श्रीसीतालक्ष्मणभरतशत्रुघ्नानुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। ओम्।